ॐ श्री गणेशाय नमः। अथ श्री महादेवस्तोत्रम्। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शंकराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय सर्वाय शंकरायार्तिहारिणे। ग्रहाधिपत्ये भगवानभ्यषिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नृतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेवनमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजाश्यं तु विनायकं श्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वतमानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषामधिपं पयसां निधिं वृक्षाणां चैव शाश्वत्थं प्लक्षं च प्रपितामहं गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चत्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्वाधिपं तक्षकमुग्रवीर्यं दिग्वाराणानामधिपं चकार गजेन्द्रमैरावतमुग्रवीर्यं सुपर्णमीशं पततामथास्व राजानमुच्छैस्रवसं चकार सिंहं मृगाणां वृषभं गवां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यषिञ्चत्सुधर्माणं तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शंकराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय सर्वाय शंकरायार्तिहारिणे। ग्रहाधिपत्ये भगवानभ्यषिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं। धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नृतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेवनमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजाश्यं तु विनायकं श्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वतमानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषामधिपं पयसां निधिं वृक्षाणां चैव शाश्वत्थं प्लक्षं च प्रपितामहं गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चत्ररथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्वाधिपं तक्षकमुग्रवीर्यं दिग्वाराणानामधिपं चकार गजेन्द्रमैरावतमुग्रवीर्यं सुपर्णमीशं पततामथास्व राजानमुच्छैस्रवसं चकार सिंहं मृगाणां वृषभं गवां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यषिञ्चत्सुधर्माणं तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय सर्वाय शङ्करायार्तिहारिणे। ग्रहाधिपत्ये भगवानभ्यषिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नृतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेवनमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं। गजाश्यं तु विनायकं। श्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वतमानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषामधिपं पयसां निधिं वृक्षाणां चैव शाश्वत्थं प्लक्षं च प्रपितामहं गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चत्र रथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्वाधिपं तक्षकमुग्रवीर्यं दिग्वाराणानामधिपं चकार गजेन्द्रमैरावतमुग्रवीर्यं सुपर्णमीशं पततामथास्व राजानमुच्छैस्रवसं चकार सिंहं मृगाणां वृषभं गवां च मृगाधिपानां सर्वं चकार सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम् अभ्यषिञ्चत्सुधर्माणं तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय सर्वाय शङ्करायार्तिहारिणे। ग्रहाधिपत्ये भगवानभ्यषिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं धर्मं पितॄणामधिपं नृतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजाश्यं तु विनायकं। श्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वतमानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषामधिपं पयसां निधिं वृक्षाणां चैव शाश्वत्थं प्लक्षं च प्रपितामहं गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चत्र रथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्वाधिपं तक्षकमुग्रवीर्यं दिग्वाराणानामधिपं चकार गजेन्द्रमैरावतमुग्रवीर्यं सुपर्णमीशं पततामथास्व। राजानमुच्छैस्रवसं चकार। सिंहं मृगाणां वृषभं गवां च मृगाधिपानां सर्वं चकार। सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम्। अभ्यषिञ्चत्सुधर्माणं तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च। पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजं। नमः शिवाय रुद्राय कद्रुद्राय प्रचेतसे मीढुष्टमाय सर्वाय शिपिविष्टाय रंहसे। नमस्ते कालकालाय नमस्ते रुद्रमन्यवे नमः शिवाय रुद्राय शङ्कराय शिवाय ते। उग्रोऽसि सर्वभूतानां नियन्तासि शिवोऽसि नः नमः शिवाय सर्वाय शङ्करायार्तिहारिणे। ग्रहाधिपत्ये भगवानभ्यषिञ्चद्दिवाकरं वृक्षाणाम् ओषधीनां च सोमं ब्रह्मा प्रजापतिः। अपां च वरुणं देवं धनानां यक्षपुङ्गवम् आदित्यानां तथा विष्णुं वसूनां पावकं तथा प्रजापतीनां दक्षं च मरुतां शक्रमेव च दैत्यानां दानवानां च प्रह्लादं दैत्यपुङ्गवं। धर्मं पितॄणामधिपं नृतिं पिशितासिनां रुद्रं पशूनां भूतानां नन्दीनां गणनायकं वीराणां वीरभद्रं च पिशाचानां भयङ्करं मातॄणां चैव चामुण्डां सर्वदेव नमस्कृतां। रुद्राणां देवदेवेशं नीललोहितमीश्वरं विघ्नानां व्योमजं देवं गजाश्यं तु विनायकं। श्रीणां देवीं उमादेवीं वचसां च सरस्वतीं विष्णुं मायाविनां चैव स्वतमानां जगतां तथा हिमवन्तं गिरीणां तु नदीनां चैव जाह्नवीं समुद्राणां च सर्वेषामधिपं पयसां निधिं। वृक्षाणां चैव शाश्वत्थं प्लक्षं च प्रपितामहं। गन्धर्वविद्याधरकिन्नराणामीशं पुनश्चत्र रथं चकार नागाधिपं वासुकिमुग्रवीर्यं सर्वाधिपं तक्षकमुग्रवीर्यं दिग्वाराणानामधिपं चकार गजेन्द्रमैरावतमुग्रवीर्यं। सुपर्णमीशं पततामथास्व राजानमुच्छैस्रवसं चकार। सिंहं मृगाणां वृषभं गवां च मृगाधिपानां सर्वं चकार। सेनाधिपानां गुहमप्रमेयं श्रुतिस्मृतीनां लकुलीशमीशम्। अभ्यषिञ्चत्सुधर्माणं तथा शङ्खापदं दिशां केतुमन्तं क्रमेणैव हेमरोमाणमेव च। पृथिव्यां पृथुमीशानं सर्वेषां तु महेश्वरं चतुर्मूर्तिषु सर्वज्ञं शङ्करं वृषभध्वजम्।